जय मारुते मंदात्मकं मारुति स्तोत्रम्। ओम नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोक विनाशाय सीताशोक विनाशिने भद्राशोक वनायास्तु दग्धलंकाय वाग्मिने गति निर्जित वाताय लक्ष्मण प्राणदाय च वनौकसां वरिष्ठाय वशिने वनवासिने तत्त्वज्ञान सुधा सिंधु निमग्राय महीयसे आंजनेयाय शूराय सुग्रीव सचिवाय ते जन्म मृत्यु भयज्ञाय सर्वक्लेशहराय च नेदिष्टाय प्रेतभूत पिशाच भयहारिणे यातनानाशनायास्तु नमो मर्कटरूपिणे यच्च राक्षस शार्दूल सर्पवृक्षिकबीह्यते महाबलाय वीराय चिरञ्जीविन उद्वते हारिणे वज्रदेहाय चोल्लङ्घितमहाद्भये बलिनामग्रगण्याय नमो नमः पाहि मारुते लाभदोषि त्वमेवाशु हनुमन् राक्षसान्तक यज्ञो जयं च मे देहि शत्रुनाशाय नाशय श्रीवासुदेवानन्द सरस्वती सङ्गीतेन वशीकरोति वरदं क्षमा जादवं राघवं यच्मामीकर चारुगात्र सुषमां विस्तारयत्यद्भुतां नानातालक कला पुनः कौशन्यवद्गायति स प्रीणतु प्रशस्तगा नरसिकव्या मोदिशाखा मृगाः संगीतपारे जततः दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं रामरक्षास्तोत्रतः मारुतिं वीरव्रजाङ्गं भक्तरक्षणदीक्षितं हनुमन्तं सदा वन्दे राममन्त्रप्रचारकं हनुमन् अञ्जनासूनो वायुपुत्र महाबल अकस्मात् आगतोत्पातं नाशयाशु नमोऽस्तु ते उद्यन्मार्तण्डतेजः प्रसर परिगता रक्तमेरुप्रभावं वज्रपान्तानुकारी प्रकरण मुखाघात संधारितारीं लोलङ्घौल लीलालुलित कलदलोद्याम दर्पान्दनाकं कालं क्रूरग्रहाणां शतभयशमनं नौमि वायोः सुबालं धीरं दरिद्रीं पदकमलमुखान्यास सम्पीडयन्तं निक्वार्णे नाशयन्तं निखिलकलिमलं तालजैः कङ्कणानां गायन्तं राम रामेत्य अतिराज रभसैः राघवं सस्मरन्तं सङ्गीताचार्यवर्यं कविकुलतिलकं मारुतिं नौमि वीरं कूर्मो मूलवदालवालवदपां नातो लतावधीशो मेघाः पल्लववत्प्रसून फलवन्नक्षत्र सूर्येन्द्रवः स्वामिन् व्योमत्तरूर्मम क्रमतले श्रुत्वेति गां मारुतेः सीतान्वेषणमादिशन् दिशतु वो रामः सहर्षः श्रियं हनुमन्नटाकतः खड्गं त्रिशूलं खड्वाङ्गं पाशमुङ्कषपर्वतं ध्रुवमुष्टिगदामुण्डं दशभिः कपिपुङ्गवम् एतान् आयुधजलानि धारयन्तं यजामहे श्रीविद्यार्णवतः स्वप्रभोवार्वाहकश्रेष्ठः श्रेतच्छत्रितपुच्छकः सुखासनमहापृष्ठः सेतुबन्धक्रियाग्रणी कदापि शुभ्रैर्वरचामरैः प्रभुं गायन् गुणान् वीजयति स्थितोग्रतः कदाप्युप्लश्लोकयति स्वनिर्मितैः चित्रैः स्तवैः श्रीहनुमात् कृताञ्जलिः बृहत् भागवतामृततः नकायुधाय भीमाय दन्तायुधधराय च विहगाय च शर्वाय वज्रदेहाय ते नमः ज्वलत्काञ्चनवर्णाय दीर्घलाङ्गूलधारिणे सौमित्री जयदात्रे च रामदूताय ते नमः नारदपुराणतः द्विभुजं स्वर्णवर्णाभं रामसेवापरायणं मौञ्जी कौपीनसहितं मां ध्यायेद् रामसेवकं रामरहस्योपानिषदि श्रीविष्णोः श्रवणे परीक्षितभवद्वैत्याः सखिः कीर्तने प्रह्लादः स्मरणे तदङ्घ्रिभजने लक्ष्मीः पृथुः पूजने अक्रूरस्त्वद्भिनन्दने कपिपतेर्दास्येत सुखेऽर्जुनः सर्वस्वात्मिन्निवेदने बलिरभूत् कृष्णार्तिरेषां परं शौर्यं दाक्ष्यं बलं धैर्यं प्राज्ञतान् नयसाधनं तेजोद्युतिर्यशो दाक्ष्यं सामर्थ्यं विनयो नयः पौरुषं विक्रमो बुद्धिः यस्मिन्नेतानि नित्यदा यस्य त्वेतानि चत्वारि वानरेन्द्र यथा तव वाल्मीकि रामायणतः
मरुत्सुतं रामपादारविन्दवन्दारु वृन्दारकमाशु वन्दे धीशक्ति भुक्तिद्युतिसिद्धयो यं कान्तां स्वकान्तामिव कामयन्ते रामचरिताब्धिरन्त्रतः स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वसंशोभिमुखाम्बुजमहं भजे हनुमन् रामपादाब्जसङ्गी वर्णिवरः शुचिः सञ्जीवनोपहर्ता मे दीर्घमायुर्ददात्विः श्रीतत्त्वनिधितः सदा राम रामेति नामामृतं ते सदा राममानिन्दनिष्यन्दकं पिबन्तं नमन्तं सुदन्तं हसन्तं हनुमन्तमन्तर्भजे तं नितान्तम्.